महागणाधिपतये नमः लक्ष्मीनारायणाय नमः पाणिनिभ्यां नमः आंष्टसिद्धाभ्यो नमः गुरुदेवताभ्यो नमः स्नाताभ्यो नमः वासुदेवताभ्यो नमः आरभ्यो नमः आरभ्यो नमः ताराचन्द्राभ्यां दक्षिणाभ्यो नमः ताभ्यो नमः ताभ्यो नमः जय श्री महागणाधिपतये नमः विघ्ननाशो विनायकः दुर्मय भारतनां भारतै नामानीय कालपि सर्वे पायैता प्रवे संग्रामे संग्रामे रामवर्धनं संप्रसन्नादनं ध्याये संदय विजयान सिद्ध जागरामेश विघ्ननाधिपति आश्रम वन्दे श्री पार्थसाधिके गौरी नारायणी सर्वदा सर्वकार्येषु मंगलानि येषां भगवान् मंगल ताराबलं चन्द्र विद्याबलं लक्ष्मी रामीरा रामराजया येषां नमः नारायण योग कृष्ण वादवदन वाणिज्य येषां वासुदे नित्यायुक्तानां योग आम्यां प्राणं भाजनं आमि कार्येषु कार्येव आमस्नाग्राम से सम्मादवण्डन आदित्य त्यागाशि काम भवानी महा आलेवे सर्वकार्येषु ताविनाय कानुब्रह्म सरस्वती नागौ सागानद सागार्य कार्यासि संगणाधिपतये पुष्पाणि गृहीत्वा कुशाद्रव्यं च मादाय विष्णु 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 श्री महापुरुषस्य विष्णोः राज्ञ्या प्रतिमानुष्य अत्यस्मै ब्रह्मणो अहिनित्य फलाराधे विष्णु प्रदेशे द्वारः गर्भे विश्वत्मनवन्तरे अष्टाविंशति युगे कलियुगे कलि प्रथम शरणे वर्धत्तारे जम्बूद्वीपे भरतपुरस्य प्रतिखण्डेः प्रदेशकरीयवञ्चीनायां क्षेत्रस्य अन्तर्गते गृहप्राङ्गणे आवाहितमण्डलस्य समकक्षेः श्रीराम सदा देवदेवता सन्निधाने वीरविक्रमादिमुहूर्ताः संवत्सरे श्री दक्षिणायने वर्षा ऋतौ श्रावणमासे पक्षे शुक्लपक्षे अद्य षष्ठम्यां सुपर्वणि तिथौ मंगलवासरान्वितायां स्वाति शुक्लचन्द्रेषु शुक्लसुपयोगेषु तैतुलशुकरणेषु राशि स्थिते श्री चन्द्रेषु सिंहराशि स्थिते सूर्येषु कर्कराशि स्थिते देवगृह बृहस्पति अन्येषु ग्रहेषु यथा यथा राशि स्थानस्थेषु तत्सु एवं ग्रहगुणविशेषण विशिष्टायां सुभेलायां सु महापण्डिततः स्वस्वगोत्रेयजमानस्य स्वनामस्य लाभ कामना हेतु स्व गृह प्रांगणे महामृत्युंजय अनुष्ठान पूजनस्य दिवसे काले आवाहित मंडलस्य पूजन हेतुः परिगणेषु पूजन उपरान्ते समस्त आवाहित पूजनम तत्र पार्थिव अभिषेक कर्मणा हेतुः जाग्रतो दूरमुदेति दैवन्तु तथैवेति संगमं ज्योतिकां ज्योतिरेकान्तन्मे मनः दोषं सर्वं
हाथों पे ओम गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणं आश्रितं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृते भद्रायै नियतः प्रणताश्मताम् सागरान्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंशकं विलासिरोगरञ्जकं वनायकैकनायकं विनाशितैर्व्यदैत्यकम् तथाशुभाशुनाशनं नमामि तं विनायकं न तेतरादिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नतातिकापुतुध्वरं सूर्यस्वरं निधिस्वरं गजेश्वरं गणेश्वरं समाश्रये परात्परं समन्तरं निरन्तरं समस्तलोकशङ्करं निरत्यदैत्यपुञ्जरं दरेतरोदरं वरं वरे भवक्तमक्षरं कृपाकरं क्षमाकरं मुदाकरं विशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरं श्री गौरीगणपतिदेवेभ्यो नमो नमः। ध्याये ध्यानान् समर्पयामि विघ्नेश्वर भगवान की जय। ओम गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोकमातराजने पुष्टि सदा तुष्टे आत्मना कुलदेवता गणेशनादता होता विद्या पूजा षोडशा या देवी सर्वभूतेषु जन्यरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु आत्मना कुलदेवी देवता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्री षोडश मातृका देवीभ्यो नमो नमः। कुलदेवी देवताभ्यो नमो नमः। ध्यायामि समर्पयामि। ओम नमो नमस्ते स्फटिका प्रभाया सुश्वेतहाराय सुमंगलाय सुसहस्राय शासनाय जराधिनाथाय नमो नमस्ते। गंगेश यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु मम पार्वते वरुणाय नमो नमः। ध्यायामि समर्पयामि। ओम देवशतमास्मृतो विश्वेश्विनोर्बाहुभ्यां पुष्पवन्ताभ्यां पाद्योपाद्यं समर्पयामि हस्त्योर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानीयं जलं समर्पयामि। स्नानीयं जलम् उपरान्तेन पञ्चामृतं स्नानं मा पञ्चभ्यः दर्शदेवमे अन्ते सोऽव्रतः सरस्वती सुमञ्जनातो देवेन भस्त्रिका। पञ्चामृतं स्नानं समर्पयामि शुद्धोदकेन स्नानं समर्पयामि शुद्धोदकेन स्नानान्ते वस्तुतु वस्त्रं मा वासुवासा प्रगीतरा श्रियान् भवति जायमाना नन्दिरा सखाया भिन्नयन्ति स्वर्थो मन जणीरायता
समर्पयामि आचमनीकेन जलं समर्पयामि अंते नैवेद्यं निवेदितम् ओम यस्पति प्रसुस्तानो मञ्चन् पगुंहषः नाभ्य आशीरन्तरिक्षमर्द्योः समवर्तत पृथिव्याभूतः श्रोत्रात् तथा लोकान् कल्पयन् गुरुगेण हविकान्ते वायुनमतन्वता वसन्तोषासेदाज्यं श्रीमद्रः सरध्यवेः निवेद्यं निवेदयामि ताम्बूलं समर्पयामि आचमनीकेन जलं समर्पयामि प्राणाय स्वाहा पानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ग्रहणाय स्वाहा अध्ये पाणित्रपूतं समर्पयामि नैवेद्यं निवेदयामि आचमनीकेन जलं समर्पयामि हस्तो प्रक्षालनं जले समर्पयामि हिरण्यगर्भः समावर्त्याग्रे भूतजातपतिरेक आशीत सतधार पृथिवीं माद्यामुते मात्स्मै देवाय अविखाय विधिं प्रदक्षिणान् समर्पयामि शान्तेः विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्विताय नागान्यनाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते भक्तार्तिनाशनपराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्ता प्रसन्नवरदाय नमो नमस्ते नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः नमस्ते रुद्ररूपाय कलिरूपाय ते नमः विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायकां त्वं विघ्नशत्रुतलनेति च सुन्दरेति भक्तप्रियेति सुखदेति फलप्रदेति विद्याप्रहेत्य गणेति च ये स्तुवन्ति तेभ्यो गणेश वरदो भव नित्यमेव तं वैष्णवे शक्तिरनन्तवीर्य विश्वस्य बीजं परमाशिमाय सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना विमुक्तिहेतुः विघ्नेश्वर देवेभ्यो नमो नमः गौरी देवेभ्यो नमो नमः प्रणदेवेभ्यो नमो नमः मातृभ्यो नमो नमः नमस्कृत्यां समर्पयामि भगवान की जय देवताभ्यो नमः मातृकाय नमः पूर्णं क्लिन्दां नमः पुष्पाणि गृहीत्वा मातृका देवीभ्यो ध्याये ध्यानम् या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां धृतधियां हृदयेषु बुद्धिं श्रद्धां सतां कुलजनप्रभवस्य लज्जां तां त्वां नतास्म परिपालयते विवेश्व श्री सुकृतमातृका देवीभ्यो नमो नमः महालक्ष्मीभ्यो नमो नमः ध्यायामि समर्पयामि चतुष्षष्टि योगिनी देवीभ्यो ध्यानम् खड्गं चक्रगदेषु चापरिघान् शूलं वसुण्डिं शिरां शङ्कां सन्ततिदिङ्गरिस्त्रण्यां सर्वाङ्गभूषप्रदां नीलास्वद्युतिमस्पाददशकां देवी महाकालिकां यामासंसपितो हरोकमलजो हन्तं मदङ्कैटभाम् अक्षस्रक्परशुङ्गरेषु कुलिशां पद्मं धनुष्कुण्डिकां दण्डां सक्तमसिन्धुचरोजजां घण्टासुनाभाजनां शूलं पाशुदर्शने युधते हस्तै प्रसन्नानां सेवे श्रीरमणदीमियमां घण्टाशूलराणि संगतकुशले चक्रं धनुषायकं हस्त्राब्जेतरतिं गणान्तविलसच्छीतां सुदुल्लिप्रां गौरी देहसमुद्भवां जगताम् आधारभूतां पूर्वामन्तसरस्वतीं मनुभजे शुम्भादित्याग्निः चतुष्षष्ठ्योगिनी देवीभ्यो नमो नमः त्रिगुणात्मिका सत्ये नमो नमः महाकाली महालक्ष्मी महासरस्वती देवीभ्यो नमो नमः ध्याये ध्यानां समर्पयामि नवग्रहमण्डलेभ्यो ध्यानं ब्रह्मा मुरारेस्तपुरान्धकारे भानुश्री भूमिषुतो बुधश्च गुरुश्च शुक्रः शनिराहुके सर्वे ग्रहाः शान्तिकरा भवन्तु सूर्य शौर्यवतेन्दुरोचपदमें शरमङ्गलं मङ्गला सर्वोदयश्च गुरुश्च गुरुदां शुक्रं शुभं
पुष्पं शंसने रावणबाहुबलाङ्गरोतगदाङ्गेतो कलस्योगते नित्यां प्रीतिकरा भवन्तु ममते सर्वेऽनुकूलाग्रहादिमुग्रमण्डलेभ्यो नमो नमः ध्याये ध्यानं समर्पयामि ओम तिष्ठदन्त महाकाय गर्भान्त गणोप भैरवाय मृत्युग्रं रुग्यातान्त वर्षे क्षेत्राधिपति सिद्धैरवाय नमो नमः क्षेत्रपालेभ्यो नमो नमः ध्यायामि समर्पयामि यं ब्रह्मा वर्णित रुद्रमरुदाय स्तुवन्ते दिव्यस्तवै वेदे साङ्गत्नो प्रसिद्धै ध्यायन्त्यं शामगा ध्यानामस्तित्वद्गतेन मनसा पश्यन्त्यं योगिनो यस्यां तं विदुषरा सुरगणा देवाय तस्मै नमो नमः श्री सर्वतोभद्रमण्डल देवेभ्यो नमो नमः ध्यायामि समर्पयामि सफेद चावल फूल लेकर के शिवलिंग को भद्र भगवान का ध्यान लगाएंगे वंदे देवोमापतिं गुरुं वंदे जगत्कारणं वंदे पन्नकभूषणं मृगधरां वंदे पशूनां पतिं वंदे शूरिशशाङ्कवह्निनयनं वंदे मुकुन्दप्रियां वंदे भक्ताञ्जलन्तरयञ्च वरदां वंदे शिवां शङ्करां श्रीलिङ्गभद्रदेवेभ्यो नमो नमः ध्यायामि समर्पयामि आवाहितमण्डलेभ्यो पूजं कर्मणात्वा ओम देवशतवार्षविदो वृषेशिनो बाहुभ्यां पुष्पहोस्ताभ्यां पाद्योपाद्यं समर्पयामि हस्तो अर्घ्यं समर्पयामि आचमनीयं जलं समर्पयामि स्नानीयेन जलं समर्पयामि अथ पञ्चामृतेन स्नानं पञ्चर्यः सरस्वतीर्मभेयन्ते स्तोत्रसः सरस्वती तु पञ्चधासो देशेय भवत सरितः पञ्चामृतं मयानितं पयोदधिगतं मधो सर्गसमायुक्तं स्नानार्थामृते गृह्यतामावाहितपञ्चलेभ्यो नमो नमः पञ्चामृतं स्नानं समर्पयामि शुद्धोदकेन स्नानं कमाल सर्वशुद्धवालो मणिवारस्य अश्विनः श्वेताः श्वेताक्षोरुणचेरुद्राय पशुपतये कारणाश्यामा अवरिता रौद्रा नभो रूपाः पार्षण्याः शुद्धोदकेन स्नानेन जलं समर्पयामि वस्तुतु पुष्पेण युवा शुभाशा प्रवीतका स उश्रियां भवति जायमानः तं धीराशः कवय उन्नयन्ति स्वाध्वो मनसा देव्ययन्तः वस्त्रं समर्पयामि ओम सुजातो चोदिखा सह शर्मवरुधामा सतस्तवः वासो अनेक स्वरूपकं तं वै वसिभा वसोः वस्वतु वस्त्रं समर्पयामि आचमनीयं जलं समर्पयामि आचमनीयं उपरान्तेन यज्ञोपवीतं समर्पणं यज्ञोपवीतं परमं पवित्रं प्रजापतिर्य सहजं पुरस्तात् आयुष्मग्नं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतस्मसि यज्ञस्त्वा यज्ञोपदेनो हत्यामि नवित्ता विभुव्यक्तं त्रिगुणं देवताभ्यः यज्ञोपवीतं समर्पयामि आचमनीयं समर्पयामि सर्वोपचारार्थी गन्धानुलेपनं वाङ्गन्धर्वा अकनुस्त्वामिनुस्वामिन्वते वामोगते सोमो राजा विद्वान्मान्यमुच्यतः ओम मोगदेः प्रतिमोदत्वं पुष्पवती प्रयुष्वरेः स्वार्चितः पारजिष्टवाः सर्वोपचारार्थी गन्धं समर्पयामि गन्धान्ते पुष्पं समर्पयामि पुष्पान्ते अक्षतं वा ओम अक्षन्नमीमदन्त ह्यवप्रियाय धूखता स्तोकतवा स्वभानवो विप्राणविष्ठय अति योजान्निन्द्रते हरे अक्षतं समर्पयामि दुर्वापुराणान् काण्डात् परोर्हन्ति परुखः परुखस्वरे देवानो दूर्वे व्रतनुसहस्रेण शतेन च दुर्वापुराणान् समर्पयामि नानापरिमतव्यानि समर्पयामि बिल्वपत्राणि वा नमो बिल्विने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च अहिरिवभोगैः पसेति माहुञ्जायां हेतिं परिवादमानः असग्नो विश्ववायुधानि विद्वान् पुमापुमापुंसं परिपादतु विश्वतः सर्वोपचारार्थे गन्धक्षपुष्पाणि समर्पयामि नानापरिमर्त्याणि समर्पयामि सुगन्धिद्रव्यं मा अयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुषीयमामृतात् देवी गन्धर्वयुक्तं महापरिमलाद्भुत
आवाहित मंडलेभ्यो नमो नमः देव्यां समर्पयामि ओम ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्ज्यो ज्योतिर्वचः स्वाहा सूर्यो वचो ज्योतिर्वचः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा गन्धाद्योगन्धुत्वा आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृहीतां धूपं दीपं दर्शयामि आघ्रापयामि आश्मन्यं जलं समर्पयामि प्रक्षालयान्ति नैवेद्यं निवेदयामि नाभ्या आशेदन्तरिक्षकुङ्केषुणार्द्यौः समवर्तत पृथिव्याम्भूमिदिशः श्रोत्रान् तथा लोकान् अकल्पयन् नित्यानन्दकरी वराभयकरी सौन्दर्य रत्नाङ्गरी निर्धूतागिरघोर पावनकरी प्रत्यक्षमाहेश्वरी प्रालयञ्जनमञ्चपावनकरीं काशीं पुरान्धेश्वरी भिक्षान्धेकपावलम्बनकरी मातान्पूर्णेश्वरी आवाहित मंडलेभ्यो नैवेद्यं निवेदयामि ताम्बूलं माजद्गुरुगेणाविका देवायन्मतन्मता वसन्तो शाशीता जमलिग्मिन्मः सद्यभिः नैवेद्यं निवेदयामि ताम्बूलं समर्पयामि आचमनिकेन धर्मं समर्पयामि प्राणाय स्वाहा पानाय स्वाहा स्मानाय स्वाहा उदानाय स्वाहा ध्यानाय स्वाहा अमृताधनुषे स्वाहा देवपाणित्रापोदं समर्पयामि नैवेद्यं निवेदयामि आचमनिकेन समर्पयामि मध्ये पाण्यं समर्पयामि जन्यगर्भः समवर्तताग्रे भूतजलातः पतिरेक आशीत् सदाधार पृथिवीं क्षेमागमे देवाय विकाविधिम् कण्यगर्भगर्भस्थं हेमधीतवशो अनन्तपुण्यफलमदा शान्तिं प्रयच्छ मे पुरादित्यां समर्पयामि नमस्तुभ्याम् चिन्तयते कामां तं तं प्राप्नोतु निश्चितां परमेश्वर्यमतुलां प्राप्स्यते भूतले पुमान् जयन्तिर्मङ्गलाकालिर्भद्रकालीकपालिनी दुर्गाश्मा शिवाधात्रे स्वाहा स्वधा नमस्तुते यत्त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वते देवी नारायणी नमस्तुते मां राजेष्टपुरान्तकारी भानुश्री भूतदशागुरुश्च शुक्रासंज्ञाभुगेतवा सर्वे ग्रहाः शान्तिकराः भवन्तु वैकुण्डलेभ्यो नमो नमः आत्मा प्रार्थनां समर्पयामि कर्मसमर्पणम् अन्याकृताय पूजाय आवाहित मंडलेभ्यो एतान्नमम इदक्षरं प्रदर्शितं मात्राहीनं चेत् भवेत् तस्यां देव प्रसीद परमेश्वरः
मम्मी बुला दी, क्या बोल रही? कुछ बोल रही है ना, वो बिना भगवान जी के रखे तो मम्मी कुछ बोल रही क्या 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 हुआ? के आसपास वाले बाबूजी कर रहे हैं। कौन ज्यादा अंक यार यार फड़क जाते हैं टाइम में पीछे बैठी देखना मजा ना मन लगेगा, ये लड़कों की तरह गाड़ी चलाते हैं। पूरा होने का बस से कर। आं ह्रीं क्रों ज्ञं रं लं वं शं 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 सः सोऽहं शिवस्य सर्वेन्द्रियाणि ओमन्वस्तो श्रोत्रमाघ्राणानि पाहूतानि ये गच्छतु तं क्षीरं तिष्ठन्तु स्वाहा नमो ज्योतिर्जुगसामागस बृहस्पतिर्जनमि मन्तरवस्वर्यं जगदगुं कमिमन्तरातो विश्वे देवागतिरमादयन्तामो प्रतिष्ठः तेभ्यो ध्यानम् ओम आयोगं कृष्णेकमे सतन्मातरं पुरः पितरं च प्रशस्तवः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षप्रियचित्राः स्थिरैरङ्गैः पुष्पाकुंसुतनो विवशेमहि देव्याहितां यदायुः ॐ यं क्रन्दः प्रसवं जायमान उच्यं समुद्राः दधिष्णान्
दधिक्रावलो अकारिकं षोडशसवादिनः दूर्वीनो मुखाकरत्रा आयुपुंसितारिभत भगवते पार्थेश्वराय देवेभ्यो नमो नमः स्नानान् समर्पयामि दधिस्नानयान्ते शुद्धोदगिनिदधिस्नानं समर्पयामि उदगिनिदधिस्नानयान्ते तेन स्नानं घृतं विमिचे घृतमस्य निर्घृते श्रितो घृतमस्वधामा अनुस्वधामा वादयत स्वाहा घृतं घृतमवक्षिहव्यं घृतेन स्नानं श्री पार्थेश्वराय महादेवेभ्यो नमो नमः घृतं स्नानं शुद्धोदगिनिस्नानयान्ते मधुस्नानं मधुपादारितायते मधुचारन्दिवेन्दवः मार्गणः सन्तोगरे मधुनतो गभो मधुमदमादिवकुम्रयः मधुयौरत्तुनः पिता मधुमानो वनस्पति मधुमान्तस्तुतोर्यः मार्गर्गावो भवन्तु नः मधुस्नानं समर्पयामि मधुस्नानयान्ते शुद्धोदगिनिस्नानं समर्पयामि शुद्धोदगिनिस्नानयान्ते स्नानम् ओम अपागुं रतमुद्यसगुं सूर्यचन्द्रगुं समहितम् अपागुं रततयो रतसन्तम्पो गृहाणां युक्तमुपायाम गृहीतो इन्द्राय त्वादृशां गृहणे खले ज्योतिन्द्रत्वादृष्टतम् पार्थेश्वराय देवेभ्यो नमो नमः सर्कराय स्नानं समर्पयामि शुद्धोदगिनिस्नानं समर्पयामि पञ्चामृतम् पंचामृतयः सरस्वती रमापि अन्ते स्तोत्रशः सरस्वती तु पञ्चदाशो देशे अभवत् सरितः श्रीपार्थेश्वराय महादेवेभ्यो नमो नमः पञ्चामृतेन स्नानान् समर्पयामि पञ्चामृतेन स्नानयान्ते शुद्धोदकेन जले स्नानान् समर्पयामि स्नानयान्ते हे गन्धोदकेन स्नानम् ओम अगुं शोनाते अगुं शौः प्रचुतां परुखा परुः गन्धते ओममवतु मदाय रसोऽच्युतः पदे श्रीसांसदाश्रीभ्यो नमो नमः पार्थेश्वराय महादेवताभ्यो नमो नमः गन्धोदकेन स्नानं समर्पयामि शुद्धोदकेन स्नानं समर्पयामि ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च भगवते सदाशिवेभ्यो नमो नमः स्नानान् समर्पयामि विधिपुत्राणि स्नानं मा विजन्तनुः कृपतिनो विशल्यो माणव उदागनिषण्यसजानुकङ्गरिः भगवते सदाशिवेभ्यो नमः पत्राणि स्नानिकेन धनं समर्पयामि पत्रान्ते स्नानिकेन धनुप्रान्तेन शुद्धोदकेन स्नानम् अद्यभोचादधिवक्तः प्रथमो जैभ्योऽभिकका अहिंस सर्वांश धान्योधराचि परा स्वः पुतेनां दाशेभ्यो नमो नमः दोदकेन स्नानं समर्पयामि वस्पोतुपकेन असौजो वसर्पति नीलकिभो विलोहितः उतैनङ्गोप अदृशन्नदृशन् आर्यः सदृष्टो मृडयार्तिनः वस्त्रं समर्पयामि आस्मन्दिकेन धनं समर्पयामि आस्मन्दिं तरुप्रान्तेन यज्ञोहितम् नमस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो ये अस्तसत्त्वानोऽहं तेभ्यो करं नमः पार्थेश्वराय महादेवताभ्यो नमो नमः यज्ञोपवीतं समर्पयामि यज्ञोपवीतान्ते आस्मन्यं जलं समर्पयामि आस्मन्यं तर्कुपरान्तेन पुष्पानुलेपनं मा धनमुभयोर्यात्योर्जान्मा जासते हस्त इकव परात भगवो पपाः तेषां शिवेभ्यो पार्थेश्वराय देवेभ्यो नमो नमः आनुलेपनं तर्कानुलेपनं समर्पयामि श्वेतक्षद्बिलपत्राणिं समर्पयामि अन्नमे मदन्ताभिप्रियाय तु कदास्तु प्रोकृष्टावति यो सांविद्रते हरे नमो बिल्बिने च कवचिने च नमो पर्वणे च वृतने च वशुताय च सुसेनाय च नमो धुन्दुभयाय च हनन्याय च
कांडात् कांडात् परोर्हन्ते परुगा परुगस्परे एफानो दूर्वे प्रतनुसहस्रेण सतेन च ओम मनो ज्योतिर्जुगदामाजस बृहस्पति जगनमिमन्तान्होत्वरिष्टं जगनाप्रतिधेनुमिवायते मुखा सम्माज भविप्रयामुजिहानः रभानवः सुषदेनाकमच्छ शिष्टे स्वाहा मुदानन्दिवो अरतिं पृथिव्या वैश्वानरमित आजानमग्निं मा कविभुं सम्राजमतिथि जनानामासन्ना पात्रं जनयन् देवाः शिखाय वषड वर्माणि ते वर्मणा साधयामि सोमस्वराजापतेनानुवस्तां पूर्वोत्परीयो वरुणते कृणोतु जन्वन्वानु देवा वदन्तु कवचाय होम ओम विश्वदक्षुषुरुतो विश्वतो मुखो विश्वतो बाहुरुत विश्वस्पाता संबाहुम्याधपति संपततेर्द्यावा भूमि जनयन् देव एकः नेत्रत्रय मुकड़ मानस्तोके तनये मान आयुकिमानो गोकुमानो स्वेपुरीरिकः मानो पीरानद्रभामधीनो रे हविमन्दः सदपितवा अवामहे अस्त्राय फट भगवान की जय। हरि ओम गणानान्त्वा गणपति गुंगवामहे प्रियाणान्त्वा प्रियपति गुंगवामहे निधीनान्त्वा निधिपति गुंगवामहे भगो महामजानि गर्भमात्मजाति गर्भधम्मा गायत्री चतुर्जगन् रूपङ्ग्यातः प्रियसुस्नेहा ककुतुजेभिः नम्यन्तु त्वा द्विपदा चतुष्पदा द्विपदा च गणपताः विनन्दा च सन्नाः सूर्येभिः नम्यन्तु त्वा ततो मातः
प्रसीद परमेश्वर नीन कृते नरसनेन सर्वक्षेत्रमः विश्व महादेव प्रियतां नमः शिष्यां सदाशिवार्पणमस्तु आरस्य विश्वरश्चदार्पणमस्तु ओम स्तोत्रके नमः शुद्धवाला सर्वशुद्धवालो मणिमानश्चयाश्विना श्वेताः श्वेताक्षोरुणचे रुद्राय पुष्पते कारणाश्यामवृत्तान् दानभोरूपा आजित्यावोष्टामयो भुवतानुर्जे ददातनाम हेरणायश्चयो वासिवतमोरसः तस्य भाजयते हनः श्रुतेर्व मातरात्मा अरङ्गमामवैक्षक्षयाय सन्मता आभोजनं याचनाः कृते राजेश्वराय महादेवेभ्यो नमो नमः शुद्धोगिनिधिष्ठानान् समर्पयामि कृष्णानयान्ते वस्त्रं कुवस्त्रं यज्ञोपवीतं समर्पयामि गोविलोहिता महादेवताभ्यो नमो नमः वस्त्रं समर्पयामि वस्त्रान्तेन आस्मन्निकेतनं समर्पयामि आस्मन्निकेतनरुक्तान्तेन विद्योपवेदं पवित्रं विजापतिर्या सहजं पुरुषात् आयुष्योक्तं प्रतिमुक्तं यज्ञोपवेदं वस्तु तेज वस्तु नीलदेवाय सहस्राक्षाय मेटुके अथो यस सत्मानो हन्तेभ्यो नमः पार्थेश्वराय महादेवेभ्यो नमो नमः समर्पयामि आस्मन्यं यज्ञोपवीतं समर्पयामि यज्ञोपवेदान्ते आस्मन्यं समर्पयामि सर्वोपचारार्थे गन्धानुलेपनं समर्पणम् ओम ब्रह्मञ्चदनमुभयोर्यार्त्योर्जाम्बाजाचते हस्तैकवा पराता भगवो भवः माङ्गन्धर्वा अकनुस्तवां दस्वां बृहस्पतिः त्वामो तदेशो राजार्त्वाञ्चर्यमुच्यत सर्वोपचारार्थे गन्धं समर्पयामि बिल्वपत्राणिं समर्पयामि नमो बिल्विने च कवचिने च नमो पर्पणे च वरुणे नमो सुधाय च सुन्दराय नमो दुन्दुभ्याय च अनन्याय च महिया भोगैः प्रजयतिं बाहुञ्जाय हितिं परिपादमानः हस्तौ विश्ववायुगानि पुंशो परिपादं विश्वताः नानाप्रियद्रव्याणि समर्पयामि दुर्वाग्नानान् चाण्डापुरोहन्ति वृथापुरस्परि देवानो दुर्विप्रतमुषत्रेण च तदेह प्रतिमोदवं भूपति प्रसूवरि असंविरुद्धा पारदृष्टमः पुष्पं समर्पयामि दुर्वाग्नानान् समर्पयामि बिल्वपत्राणि समर्पयामि पार्थेश्वराय महादेवेभ्यो नमो नमः प्रियश्चमे आवश्यमे मासश्चमे दिनश्चमे उद्गश्चमे गर्भश्चमे विघ्नश्चमे मेणश्चमे शामश्चमे नीवारश्चमे गोधूमश्चमे उदरश्चमे जगेन कल्पन्ताम् नानापरिमळानि समर्पयामि स्पन्दिते समर्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा पूर्वारुकमिव बन्धनानुचोर्मुक्षीयमामृतात् नामसास्येभ्यः नानापरिमलद्रव्याणि समर्पयामि नानापरिमलान्तेः कारशिरस्य समुदस्य त्वाक्षियात्य उन्नयामि समापो अभिमर्मगणेशमोकधीः नोकणभवा पार्थेश्वराय महादेवेभ्यो नमः फलं समर्पयामि पुष्पाणि समर्पयामि नानापरिमलद्रव्याणि समर्पयामि ओम दोरशे दोर्वदोर्वन्दं दोर्वतायोष्मान् दोर्वदितं दोर्वयं वयं दोर्वा महादेवाय पठितमिमं कृति नमः पवित्रमं विशुद्धमां देव्यहूतमं चन्द्रमा मनसो जातुक्षो सूर्यो जायत रोदाद्वायुषराजमुखाग्निरायत सर्वसिद्धाय महादेवेभ्यो नमः कर्पूरगौरं करुणावतारं चन्द्राधारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि
दीपं दर्शयामि आघ्रापयामि नाचमन्यं समर्पयामि याचमनयान्ते हस्तौ प्रक्षालयान्ते नैवेद्यं निवेदितम् ओम याफली निर्जा अफला अपुष्पा राष्ट्र पुष्पिणे हे बृहस्पति पुष्पस्मानो धनचंदकं अतः नमस्कारिताय नारदा विष्णु भाव्यं देवाहुभ्यां तव धन्वने तुजां सुदाचे गुरुमर्माने विद्यं निवेदयामि ताम्बूलं समर्पयामि शून्यं समर्पयामि प्राणाय स्वापानाय स्वसुना सुनाप्यान स्वघ्राणाय सन्ध्ये पाणि उत्तरापुलधनं समर्पयामि मुख्याचन्यं समर्पयामि सर्वोपचारार्थे तेन समर्पयामि नैवेद्यं निवेदयामि ओम यदं यदपारादानं यदपूर्वं यादस्य दक्षिणा तदनिर्वैश्वकर्मणा स्वदेवे कुरु तथत ये पाठस्राय शास्त्रा श्रीभ्यो मार्गदर्शनां समर्पयामि सर्वदक्षिणान्तेः कृत्यां अस्माकं गिरिजापति सहचरा प्राणं शरीरं गृहा पूजां देवसेवोपभोगरचना नित्या समाधिस्थितिः ताराप्रदयो प्रदक्षिणविधिस्तोत्राणि सर्वाणि गिरौ यद्यात् कर्म करोमि तत्प्रतिकिलं आराधनं करचरकृतं वा कायजं कर्मजं वा सपन्नेकजं वा मानसं वा पदार्थात् विहितं वा सर्वमेतं जय जय करुणाब्धे महादेव शम्भोः अपराधसहस्राणि गृह्यन्ते ह्यशं मया सूह्यमिति मां मत्वां तां परमेश्वरा श्रीपार्श्वेश्वराय महादेवीभ्यो नमः प्रार्थनां समर्पयामि भगवान की जय।
की जय। ओम जय शिव ओंकारा मन रट शिव ओंकारा ब्रह्मा वेदो सदा शिव बोले भोलेनाथ महादेव हर नाम निराला ओम हर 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 महादेव निराला
शङ्कराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय नमः शिवाय नमः शिवाय आतवेत्रतानि प्रचलन्ते स्थानि गन्धानि एकाग्रं सहस्योर्जने धन्मान् तन्मे यामिकानि च पापानि च सर्वान्तकानि च सर्वाणि पश्चायां